हं सं तं पं वं वं मं मं हं हं सं सं तं तं पं पं झं झं झ्वीं झ्वीं क्ष्वीं क्ष्वीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमो हते भगवते श्रीमते ॐ ह्रीं क्रौं मं पापं खण्डय खण्डय जहि जहि दह दह पच पच पाचय पाचय ॐ नमो अर्हं झं झ्वीं क्ष्वीं हं सं झं वं ह्राया सः क्षां क्षीं क्षूं क्षें क्षें क्षौं शं शं शां श्वीं ह्रां ह्रीं ह्रूं ह्रीं ह्रैं ह्रूं ह्रौं ह्रं ह्रा द्रां द्रीं द्रावय द्रावय नमो रते भगवते श्रीमते ठा ठा अस्माकं श्रेष्ठ श्रीमान गौरव जैन जी, रजनी जैन जी, मेरू जैन जी, समस्त संयुक्त संस्थानावधानं समस्त संयुक्त सपरिवारस्य श्रेष्ठी श्रीमान अभिषेक मवई जी सपरिवारस्य, श्रेष्ठी श्रीमान आकाश जैन जी सपरिवार, श्रेष्ठी श्रीमान अभिषेक पाल जैन जी सपरिवार, समस्त देखने वाले, सुनने वाले, करने वाले, अनुमोदना करने वाले सपरिवारस्य सकल दिगंबर जैन समाजस्य श्रीरस्तु, वृद्धिरस्तु, तुष्टिरस्तु, पुष्टिरस्तु, शांतिरस्तु, कांतिरस्तु, कल्याणमस्तु स्वाहा। एवं अस्माकं उपस्थित समस्त शांति धाराकर्ता परिवारस्य सर्वकार्य सिद्ध्यर्थं सर्व विघ्न निवारणार्थं श्रीमद्भगवतः सर्वज्ञ परमेष्टि परम पवित्राय नमो नमः। अस्माकं उपस्थित समस्त शांति धाराकर्ता परिवारस्य श्री शांति भट्टारक पाद पद्म प्रसाद सद्धर्म श्री बलायु आरोग्य वृद्धिरस्तु, सद्धर्म शशिष्य परिशिष्य वर्गाः प्रसीदन्तु नः। ॐ विश्वादय श्री।